अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलम् शङ्खपालं धृतराष्ट्रं तक्षकं कालियं तदा। फलश्रुति। एतानि नवनामानि नागानां च महात्मनां सायंकाले पटे नित्यं प्रातःकाले विशेषतः। संतानं प्राप्यते नूनं संतानस्य च रक्षकाः सर्वबाधा विनिर्मुक्तः सर्वत्र विजयी भवेत्। सर्पदर्शनकाले वा पूजाकाले जयः पटेत् तस्य विषभयं नास्ति सर्वत्र विजयी भवेत्। ॐ नागराजाय नमः। प्रार्थयामि नमस्करोमि इति नवनागस्तोत्रम्।